ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठरायं ब्रह्मणां ब्रह्मणस्तत आनशृण्वन्नोतिभिः से दसादनम् अध लघु लघन्यासः ॐ अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोर ऋषिः अघोरऋषि अनुष्टप्छन्दः सङ्कर्षणमूर्तस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवत नमः शिवायेति बीजं शिवतरायेति शक्तिः श्री महादेवाएति कीलकिव प्रसाद सिद्ध्ये जपे विनियग ओम अग्निहोत्रात्त्म अंगुष्ठाभ्या नमः ओम दर्शपूर्णमात्म तर्जनीभ्या नमः ओम चातर्मात्म मध्यमाभ्यां निरूपशुबंधात्मने नमः नमः सर्वकृत्वात्मने ज्योतिषोत्म नमः ओम अग्निहोत्रात्मने हृदयाय नम ओं दर्शपूर्णमात्मने स्वाहा। शिसे स्वाहां चातुर्मात्म शिखाय वे ओं पशुबंधात्मने कवचा हुुम ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् ॐ सर्वक्रत्वात्मने अस्त्राय फट् ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् ॐ आपातलनभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्दामृतैः अस्तोकाप्लुतमेकमेषमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोभिसिञ्चेच्छिवम् ॐ पीठं यस्य धरित्रे जलधरकलशं लिङ्गमाकाशमूर्तिम् नक्षत्रं पुष्पमाल्यं ग्रहगणकुसुमं चन्द्रवह्र्कनेत्रं कुक्षेः सप्तसमुद्रं हिमगिरिशयनं सप्त पातालपादं वेदं वक्त्रं षडङ्गं दशदिशिवसनं दिव्यलिङ्गं नमामि ॐ ब्रह्माण्डो व्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाक्कपर्दाकलितशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालाप्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रः सूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम् ॐ सञ्च मे मयश्च मे प्रियं च मेनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं विश्वञ्च मे महश्च मे संविच्छ मे ज्ञात्रं मे शोश्च मे प्रसोश्च मे शेरं मे लयश्च लयश्च मरुतं च मे अमृतं च मे यक्ष्मञ्च मे नामयच्छ मे जीवातुच्छ मे दे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे अभयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे ॐ शान्तिश्शान्तिश्शान्तिः शान्त हरिः ॐ